स्थिराम् चञ्चलत्वात् स्थितिं स्थिराम् चञ्चलत्वात् स्थितिं स्थिराम्। अर्जुन उवाच योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन। अर्जुन उवाच योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन। अर्जुन उवाच योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन। एतस्याहं न पश्यामि चञ्चलत्वात् स्थितिं स्थिराम्। एतस्याहं न पश्यामि चञ्चलत्वात् स्थितिं स्थिराम्। एतस्याहं न पश्यामि चञ्चलत्वात् स्थितिं स्थिराम्। अर्जुन उवाच योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन। एतस्याहं न पश्यामि चञ्चलत्वात् स्थितिं स्थिराम्। योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन। एतस्याहं न पश्यामि चञ्चलत्वात् स्थितिं स्थिराम्। अर्जुन उवाच योऽयं योगस्त्वया योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन। एतस्याहं न पश्यामि चञ्चलत्वात् स्थितिं स्थिराम्। चञ्चलं हि मनः कृष्ण चञ्चलं हि मनः कृष्ण चञ्चलं हि मनः कृष्ण। प्रमाथि बलवदृढम्। प्रमाधिबलवदृढम् प्रमाधिबलवदृढम्। तस्याहं निग्रहं मन्ये तस्याहं निग्रहं मन्ये तस्याहं निग्रहं मन्ये। वायोरिव सुदुष्करम्। वायोरिव सुदुष्करं वायोरिव सु वायोरिव सुदुष्करम्। चञ्चलं हि मनः कृष्ण प्रमाथि बलवदृढम्। चञ्चलं हि मनः कृष्ण प्रमाधिबलवदृढम्। चञ्चलं हि मनः कृष्ण प्रमाधिबलवदृढम्। तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करम्। तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करम्। तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करम्। चञ्चलं हि मनः कृष्ण प्रमाथि बलवदृढम्। तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करम्। चञ्चलं हि मनः कृष्ण प्रमादि प्रमादि बलवदृढम्। तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करम्। चञ्चलं हि मनः कृष्ण प्रमादि बलवदृढम्। तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करम्। श्रीभगवानुवाच असंशयं महाबाहो श्रीभगवानुवाच असंशयं महाबाहो। श्रीभगवानुवाच असंशयं महाबाहो। मनो दुर्निग्रहं चलम्। मनो दुर्निग्रहं चलम् मनो दुर्निग्रहं चलम्। अभ्यासेन तु कौन्तेय अभ्यासेन तु कौन्तेय
अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते वैराग्येण च गृह्यते वैराग्येण च गृह्यते श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येण चलं गृह्यते असंशयं श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय వైరాగ్యేణ చ గృహ్యతే సారీ ఇందాక తప్పు చదివాను असंयतात्मना योगः అసంయాతాత్మనా యోగః అసంయాతాత్మనా యోగః మళ్ళా అసంయతాత్మనా యోగః దుష్ప్రాప కామ పెట్టుకోవాలి అచ్చొచ్చింది దుష్ప్రాప ఇతి మే మతిః దుష్ప్రాప ఇతి మే మతిః దుష్ప్రాప ఇతి మే మతిః వశ్యాత్మనా తు యతతా వశ్యాత్మనా తు యతతా వశ్యాత్మనా తు యతతా శక్యో వాప్తుముపాయతః శక్యో వాప్తుముపాయతః శక్యో వాప్తుముపాయతః असंयतात्मना योगः दुष्प्राप इति मे मतिः అసంయతాత్మనా యోగః దుష్ప్రాప ఇతి మే మతిః అసంయతాత్మనా యోగః దుష్ప్రాప ఇతి మే మతిః वश्यात्मना तु यतता शक्यो वाप्तुमुपायतः వశ్యాత్మనా తు యతతా శక్యో వాప్తుముపాయతః వశ్యాత్మనా తు యతతా శక్యో వాప్తుముపాయతః असंयतात्मना योगः दुष्प्राप इति मे मतिः वश्यात्मना तु यतता शक्यो वाप्तुमुपायतः అసంయతాత్మనా యోగః దుష్ప్రాప ఇతి మే మతిః వశ్యాత్మనా తు యతతా శక్యో వాప్తుముపాయతః అసంయతాత్మనా యోగః దుష్ప్రాప ఇతి మే మతిః వశ్యాత్మనా తు యతతా శక్యో వాప్తుముపాయతః अर्जुन उवाच अयति श्रद्धयोपेतः अर्जुन उवाच अयति श्रद्धयोपेतः अर्जुन उवाच अयति श्रद्धयोपेतः योगाच्चलितमानसः
योगाच्छलितमानसः योगाच्छलितमानसः अप्राप्य योगसंसिद्धिम् अप्राप्य योगसंसिद्धिम् अप्राप्य योगसंसिद्धिम् कां गतिं कृष्ण गच्छति कां गतिं कृष्ण गच्छति कां गतिं कृष्ण गच्छति अर्जुन उवाच अयति श्रद्धयोपेतः योगाच्चलितमानसः अर्जुन उवाच आयति श्रद्धयोपेतः योगाच्चलितमानसः अर्जुन उवाच आयति श्रद्धयोपेतः योगाच्चलितमानसः अप्राप्य योगसंसिद्धिं कां गतिं कृष्ण गच्छति अप्राप्य योगसंसिद्धिं कां गतिं कृष्ण गच्छति अप्राप्य योगसंसिद्धिं कां गतिं कृष्ण गच्छति अर्जुन उवाच अयति श्रद्धयोपेतः योगाच्चलितमानसः अप्राप्य योगसंसिद्धिं कां गतिं कृष्ण गच्छति अयति श्रद्धयोपेतः योगाच्चलितमानसः अप्राप्य योगसंसिद्धिं कां गतिं कृष्ण गच्छति अयति श्रद्धयोपेतः योगाच्चलितमानसः अप्राप्य योगसंसिद्धिं कां गतिं कृष्ण गच्छति कच्छिन्नो भयविभ्रष्टः कच्छिन्नो भयविभ्रष्टः कच्छिन्नो भयविभ्रष्टः छिन्नाभ्रमिव नश्यति छिन्नाभ्रमिव नश्यति छिन्नाभ्रमिव नश्यति अप्रतिष्ठो महाबाहो अप्रतिष्ठो महाबाहो अप्रतिष्ठो महाबाहो విమూఢో బ్రహ్మ ఇక్కడ బ్రహ్మణ పక్కన ఎఫ్ రాసుకోవాలి పక్కన విసర్గం పా వచ్చింది ఎఫ్ రాసుకో బ్రహ్మణ విమూఢో బ్రహ్మణ పథి विमूढो ब्रह्मणः पथि विमूढो ब्रह्मणः पथि कच्छिन्नो भय विभ्रष्टः छिन्नाभ्रमिव नश्यति कच्छिन्नो भयविभ्रष्टः भ्रमिव नश्यति कच्छिन्नो भयविभ्रष्टः छिन्नाभ्रमिव नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणः पथि अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणः पथि अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणः पथि पथि कच्छिन्नो भयविभ्रष्टः छिन्नाभ्रमिव नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणः पथि कच्छिन्नो भयविभ्रष्टः छिन्नाभ्रमिव नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणः पथि कच्छिन्नो भयविभ्रष्टः छिन्नाभ्रमिव नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणः पथि एतन्मे संशयं कृष्ण ये तन्मे संशयं कृष्ण
एतन्मे संशयं कृष्ण हेतुमर्हस्य शेषतः चेत्तुमर्हस्य शेषतः चेत्तुमर्हस्य शेषतः त्वदन्यः संशयस्यास्य त्वदन्यः संशयस्यास्य त्वदन्यः संशयस्यास्य चेत्ता न ह्युपपद्यते चेत्ता न ह्युपपद्यते चेत्ता न ह्युपपद्यते एतन्मे संशयं कृष्ण छेत्तुमर्हस्य शेषतः एतन्मे संशयं कृष्ण चेत्तुमर्हस्य शेषतः एतन्मे संशयं कृष्ण चेत्तुमर्हस्य शेषतः त्वदन्यः संशयस्यास्य चेत्ता न ह्युपपद्यते त्वदन्यः संशयस्यास्य चेत्ता न ह्युपपद्यते त्वदन्यः संशयस्यास्य चेत्ता न ह्युपपद्यते एतन्मे संशयं कृष्ण छेत्तुमर्हस्य शेषतः त्वदन्यः संशयस्यास्य चेत्ता न ह्युपपद्यते एतन्मे संशयं कृष्ण चेत्तुमर्हस्य शेषतः त्वदन्यः संशयस्यास्य चेत्ता न ह्युपपद्यते एतन्मे संशयं कृष्ण चेत्तुमर्हस्य शेषतः त्वदन्यः संशयस्यास्य चेत्ता न ह्युपपद्यते जय गुरुदत्त जय गुरुदत्त ఓకే థ్యాంక్ యూ రమ్య గారు ఓకే మేడం థ్యాంక్ యూ ఓకే ఒక్క నిమిషం